वेधास्वाङ्गोजित कृष्णो दृढ सङ्कर्षणोच्युतः वरुणो वृक्षपुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुर्दानुनो द्रविणप्रदः दिवस्पृक् सर्वदृग्व्यासो वाचस्पतिरयो निजः त्रिशाममासामगधसामनिर्वाणं भेषजं भीषक् सन्न्यासपृच्छामशान्तो निष्ठा शान्तिपरायणम् शुभाङ्गशान्तिदस्रश्को चक्षुर्निशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोक शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रद्युम्नो मितविक्रमः कालमेमिनिहा वीरशौरिशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपालहिं कामिकान्तः कृतागमः अनिर्देशवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्यो ब्राह्मण
वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाः हविः सद्गति सद्वृत्ति सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेव सर्वासु निलयो ननल दर्पः दर्पदो दृक्पुधोरो भथ पराजितः विश्वमूर्तिर्महामूर्तिर्दीपं मूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तशतमूर्तिशताननः एको नैकसव कः किं यत्तत्पदमुत्तमम् लोकबन्धुरुलोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमः शून्यो कृताशीरचलश्चलः अमानिमानदो मान्यो लोकस्वामी त्रिलोकधत्तः सुमेधा मेधजो धन्य सत्य मेधाधराधरः तेजो वृषो द्युतिधर सर्वशस्त्रभृतावरः रग्रह निग्रह व्यग्रनैकशृङ्गो गदाग्रजः चतुर्बाहुश्चतुर्व्यूहश्चतुर्वितिथः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहा दुरावासो दुरारिहा तन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दोरत्ननाभ सुलोचनः अर्को वाजसनः शृङ्गिजयन्तः सर्वविजयी सुवर्णविन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महारथो महागर्तो महाभूतो महानिधिः कुमुदकुन्दरकुन्द पर्जन्यपावनो नीलः अमृताशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरो अश्वत्थ
सप्त जीव सप्तैधा सप्तवाहनः अमूर्तिरनघोचिन्तो भयकृद्भयनाशनः अणुर्बृहत्कृशस्थूलो गुणवृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभूत्कथितो योगी योगीश सर्वकामनः आश्रमश्रमणक्षाम सुपर्णो वाहनः धनुर्धरोभिरुर्वेदो दण्डो दमयिता दम्भः अपराजितः सर्वसहो नियन्ता निमोऽयमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्राय रियारहोरः प्रेतृत्मेदिवर्धनः विहाय सगतिर्ज्योति सुरुचिहुतभुग्विभुः रविर्विरोचन सूर्य सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः इमिर्णन्नः सदामर्षि लोकाधिष्ठानबभूतः सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्तिदक्षिरः हरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिण क्षमिणावर विद्वत्तमो वीतभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशा अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदग जननो जनजन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजोदयः ऊर्ध्वः सत्पथाचारः त्राणगः प्रणवप्पनः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवन तत्त्वं तत्त्वविदिर्कात्मा जन्मभित्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञयज्ञयज्ञयज्ञकी यज्ञभुग्यज्ञसाधनः यज्ञभृत्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञ
जातो वैखान सामगायनः देवकीनन्दनः स्रष्ट क्षितीश पापनाशनः शङ्खवृन्नन्दकी चक्री शरङ्गभन्वा गदाधरः रथाङ्गपाणिरक्षोभ्य सर्वप्रहरणायुध ॐ नम इतिदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितम् यैदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्प्रेह च मानवहम् वेदान्तगो ब्राह्मण स्यात् क्षत्रियो विजयी भवेत् वैश्योधनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्मम् अर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजा भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशःप्नोति विपुलं व्याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयप्राप्नोतिनुत्तमम् न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो द्योतिमान् बलरूपगुणान्वितः रोगार्थमुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान्मुच्येत भीतस्तु मुच्येतापन्न आपदः दुर्गान्यतित्रत्याशु पुरुषः पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यभक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायण सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेवभक्तानां शुभं विद्यते क्वचित् जन्म मृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमधीयानः श्रद्धा भक्ति समन्वितः युज्येतात्मसुखक्षान्तिश्री धृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौसचन्द्रार्कनक्षत्रा खन्दिषो भूर्महोदधिः वासुदेवस्य वीरेण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसम् जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजो बलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः
आचारप्रभवो धर्मो धर्मस्य प्रभुर्च्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वं जनार्दनात् एको विष्णुर्महद्भवं पृथग्भूतान्यनेकशः त्रिलोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुग्व्ययः इमं स्तवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषश्रेयः प्राप्तुं तु सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुवयं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभम् ॐ तत्सदिति श्रीमहाभारते शतसाहस्रिकायां संहितायाम् अनुशासनपर्वणि श्रीविष्णुस्य सहस्रनामस्तोत्रं